मामीश्वरम् सच्चिदानन्दरूपम् लसत् कुण्डलम् गोकुले भ्राचमानम् यशोदाभियो लूखला धावमानम् परामृष्टमत्यन्ततो धृत्य गोप्या रुदन्तम् मुहुर्नेत्र युग्मम् नृजन्तम् कराम्भोज युग्मेन सातङ्कनेत्रम् मुहुश्वास कम्पत्रिरेखाङ्क कण्ठस्थितग्रैवम् दामोदरम् भक्तिबद्धम् इतीदृक् स्वलीलाभिरानन्दकुण्डे स्वघोषम् निमज्जन्तमाख्यापयन्तम् तदीयेषितज्ञेषु भक्तैर्जितत्वम् पुनः प्रेमतस्तम् शतावृत्तिवन्दे परम देव मोक्षम न मोक्षावधि व न चान्यम वृणेहम वरेशादपीह इदंते व पूर्णाथ गोपाल बालम सदा मे मनस्या विरास्ताम कि मन्यैः इदंते मुखां भोज मत्यंत नीलैर्वृतं कुंतलैः रक्तैश्च गोप्या

कुबेरात्मजौ बद्ध मूर्त यदया मोचितौ भक्तिभाज कतौ तथा प्रेम भक्ति स्वे प्रयच न मोक्षे ग्रहो नमस्ते स्तु ताफुर तो दी धानेदी दरायाथ विश्व धाने नमो राधिकायै त्वदीय नमो नमोऽनन्त लीलाय देवाय तुभ्यम् नमामीश्वरम् सच्चिदानन्द रूपम् लसत्कुण्डलम् गोकुले भ्राचमानम् यशोदाभियो लूखला धावमानम् परामृष्टमत्यन्ततो धृत्य गोप्या ृतन्तम् मुहुर्नेत्र युग्मम् रुजन्तम् कराम्भोज युग्मेन सातङ्कनेत्रम् मुहुश्वास कम्पत्रिरेखाङ्क दामोदरम् भक्तिबद्धम् इति स्वघोषम् निमज्जन्तमाख्यापयन्तम् तदीयु भक्र्जित पुनः प्रेमतस्त शतावृत्ति वंदे वरम दोक्ष न मोक्षावधि व न च्यम वृणेहम वरेशादीदंते पुर्नाथ गोपाल सदा मे मनस्या विरास्ताम् किमन्यैः इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतङ्कुन्तलैस्निग्धरक्तैश्च गोप्या मुहुश्चुम्बितम् बिम्बरक्ता मे मनस्या विरास्तामलम् लक्ष नमो देव दामोदरा विष्ण प्रसीद प्रभो दुख जालाम कृपा दृष्टि दीनम बता नो गृहाश माग्य मेंध्यक्षिदृश्य कुबेरात्मज बद्ध भक्तिभाजौ प्रेम भक्ति स्व्ये प्रय मोक्षे ग्रहो मे स्ति दामोदरे नमस्ते स्तु दामने स्फुरदीप्ति धामने तदीयो दरायाथ विश्वस्य धामने नमो राधिकायै नमो नंत देवाय तुभ्यम्